इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः दीपकः सौलंकी। आदौ मुख्य वार्ताः। गतदिवसे प्रधानमन्त्री नरेन्द्र मोदी अथ च बांग्लादेशस्य प्रधानमन्त्री शेख हसीना एतयः द्वयोः वार्ताः पुरस्सरं नवदिल्ल्यां भारत बांग्लादेशयोः मध्ये सप्त अनुबन्धनानि हस्ताक्षरितवन्तौ। संयुक्तरूपेण मैत्री सुपर थर्मल पावर प्रोजेक्ट इत्यस्याः परियोजनायाः प्रथम चरणस्य अनावरणं कृतवन्तौ च। अद्यतः प्रारब्धा द्वितीया भारत जापान 2+2 इति मन्त्रिस्तरीयाः वार्तायाः कृते रक्षामन्त्री राजनाथसिंहः, विदेशमन्त्री एस जयशंकरः च आधिकारिकी यात्रायां जापानदेशे गमिष्यन्ति। अपि च केन्द्रीय सड़क परिवहन एवं राजमार्ग मंत्री नितिन गडकरी उक्तवान् यत् कार्याने उपविष्टानां सर्वेषां यात्रिणां कृते आसन पट्टी बन्धनम् इदानीम् अनिवार्यं भविष्यति। प्रियाः श्रोतारः, देशे कोविड महामारी संकटम् इदानीमपि पूर्णतो न दूरीभूतम्। भवन्तः प्रार्थ्यन्ते यत् कोविड सूच्यौषधम् अवश्यमेव स्वीकुर्वन्तु, अनवधानतां नैव आचरन्तु, सहैव सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्वन्तु। मुखनासिकावरकं धारयन्तु, दैहिकदूरतां पालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु, औषधमपि समवधानता अपि। इदानीं वार्ताः विस्तरेण। गतदिवसे प्रधानमन्त्री नरेन्द्र मोदी अथ च बांग्लादेशस्य प्रधानमन्त्री शेख हसीना नवदिल्ल्यां भारत बांग्लादेशयोः मध्ये परस्पर सहयोगं सम्बन्धान् च सुदृढं कर्तुं द्विपक्षीय वार्तोपवेशनं कृतवन्तौ। द्वयोः नेतृत्वे भारत बांग्लादेशयोः प्रतिनिधिमण्डल स्तरीया वार्ता संजाता। प्रधानमन्त्री नरेन्द्र मोदी शेख हसीना च वार्तायाः अनन्तरं संयुक्तरूपेण मैत्री सुपर थर्मल पावर प्रोजेक्ट इत्यस्याः परियोजनायाः प्रथम चरणस्य अनावरणं कृतवन्तौ। अवधेयं यत् अस्याः परियोजनायाः निर्माणं भारतस्य वित्तपोषणं योजनायाः अन्तर्गतं क्रियते। अनया बांग्लादेशस्य राष्ट्रिय ऊर्जा क्षमतायाः 20-23 मेगावाट परिमिता विद्युत ऊर्जा योजयिष्यति। द्वयोः देशयोर्मध्ये जलसंसाधनं, रेलयात्रा, विज्ञान प्रौद्योगिकी, अन्तरिक्ष प्रौद्योगिकी प्रभृतिषु विषयेषु सप्त सन्धयः संजाता। एतासु प्रसारभारती, बांग्लादेश टेलीविजन इत्यनयोः मध्ये प्रसारण क्षेत्रे सहयोगं वर्धितुं सन्धिज्ञापनम् अपि सम्मिलितम् अस्ति। ध्यानास्पदं वर्तते यत् श्रीमती हसीना भारतस्य चतुर्दिवसीय यात्रायां परह्यः दिल्लीं प्राप्तवती। इतः पूर्वं पत्रकारैः सह जातायां वार्तायां बांग्लादेशस्य प्रधानमन्त्री प्रोक्तवती यत् भारतं बांग्लादेशस्य मित्रम् अस्ति। तया बांग्लादेशस्य मुक्तिसंग्रामे भारतस्य योगदानम् अपि स्मृतम्। अद्यतः प्रारब्ध द्वितीया भारत जापान 2+2 इति मन्त्रिस्तरीया वार्तायाः कृते रक्षामन्त्री राजनाथ सिंह, विदेशमन्त्री एस जयशंकरः च आधिकारिकी यात्रायां जापान देशे गमिष्यन्ति। चतुर्दिवसीया यात्रायां मन्त्रिद्वयं रक्षामन्त्रालयी वार्ता, वैदेशिक मन्त्रयः सामरिकी वार्ता च इत्येतासु स्वसमकक्षैः सह भागं गृहीष्यन्ति। भारत जापान विशिष्ट सामरिकी वैश्विकी सहभागिता लोकतन्त्रं, स्वातन्त्रं, विधिशासनं च इत्येतेषु मूल्येषु आधारितं वर्तते। केन्द्रीय सड़क परिवहन राजमार्गं च मन्त्री नितिन गडकरी उक्तवान् यत् कार्याने उपविष्टानां सर्वेषां यात्रिणां कृते आसनपट्टीबन्धनम् इदानीम् अनिवार्यं भविष्यति। नवदिल्ल्याम् एकस्मिन् कार्यक्रमे श्रीगडकरी उक्तवान् यत् आगामि त्रिषु दिवसेषु सर्वकार अस्य कृते आदेशम् अपसारितं करिष्यति। यो कोऽपि जनः कार्याने यात्रा करिष्यति तथा अग्रे वा पश्चभागे तिष्ठति परन्तु आसनपट्टी धारणं न करिष्यति तर्हि तस्य जनस्य कृते दण्डस्य प्रावधानं भविष्यति। गतदिवसे आवास एवं नगरीय कार्यमन्त्री हर्षदीप सिंह पुरी अन्ताराष्ट्रिय ऊर्जा मन्त्र इत्यस्य महासचिव जोसेफ मैकमोनिकल वर्येण सह